Namasarvebhyah. Namaste to all. Welcome to the 5th class of Sankshepa Ramayana Parayana Abhyasaha. We will start the class with the Mangala Shlokas. Gurureva gatihi gurumeva bhaje gurunaiva sahasmi namo gurave na guro paramam shishurasmi guroho matirasti gurau mama pahi guro ब्रवीमि संस्कृतं वाचा ध्यायामि संस्कृतं हृदा कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम् यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः. At the beginning of the class, we will do Parayanam of the first 40 shlokas and then learn from the 41st. So today, I request some of the participants to chant. Right? Each person can chant 4 shlokas. So that we'll get a chance for 10 people. And a request, those who had a chance yesterday, please don't raise your hands, because there are like almost 50-60 people who had raised hands yesterday. We could give a chance to only around 30 people, so the rest can have a chance, right? So please, those who didn't get a chance yesterday, please raise your hands. We will chant. Okay. Jai Shri Magin. Yes, chant please. No. A.V. Jayashri, would you like to? There seems to be a problem with your connection. Yeah. No problem. We will try later. Please mute yourself. Sorry. Dr. Hemalata. Ram. Yes, please. अथ संक्षेप रामायणं तपस्वाध्याय निरतं तपस्वी वाग्विधांवरं नारदं परिप्रप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्. Next, कोन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान्तकः कः समर्थश्च कश्चैक प्रियदर्शनः. कश्चैक प्रियदर्शनः. कश्चैक प्रियदर्शनः. अस्तु, धन्यवादः. शुभा. राम आत्मवान् को जितक्रोधः द्युतिमान् को न शूयकः कस्य बिभ्यति देवाश जातरोषस्य संयुगे एतादिच्छा
एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोषि ज्ञानमेवं विदन्नरम् Samarthosi, not she. Maharshe tvam samarthosi. महर्षे त्वं समर्थोषि Shina. महर्षे त्वं समर्थोषि ज्ञातुमेवं विदन्नरं श्रुत्वा चैतत्त्रिलोक्यग वाल्मीकिर्नारदो वचः श्रूयतामिति चामत्र्य प्रहर्षतो वाक्यमब्रवीत् बहवो Enough. Dhanyavadaha. Next. Geeta Ashok. राम राम भगिनी Ah. भगवो दुर्लभाक्षैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा Vakshyamyaham. मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतान् नरः Ikshvako. इक्ष्वाकुवंश प्रभवः रामो नाम जनैः श्रुतः नियतात्मा महावीर्यः धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः सम्बग्रीवो महाहनुः. Very good. Thank you. Vishwa MS. भगिनी जय श्रीराम. हाँ. महोरस्को महेश्वासः खूडजत्रुररिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्पङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षः लक्ष्मीमाञ्छुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानं च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान्. Very good. Your Mahapranas are very good. Thank you, Samyak. Bhagini. Next. Usha Iyer. प्रजापतिः समः श्रीमान् धाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता. Sorry. रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः. अदीनात्मा विचक्षणः. Very good. Thank you. Rameshwari. सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैकप्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव.
विष्णुना सदृशो वीरे सोमवत् प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः. Very good. Venkateshwaran. Gopal. నమస్కారం. ఇది శ్లోకం Ha. సమస్త్యాగే సత్యే ధర్మ ఇవాపరః తమేవం గుణ సంపన్నం రామం సత్యపరాక్రమం జ్యేష్టం శ్రేష్ఠ గుణైర్యుక్తం ప్రియం దశరథః సుతం ప్రకృతీనాం హితైర్యుక్తం ప్రకృతి ప్రియకామ్యయా యౌవరాజ్యేన సంయోక్తుం ఐచ్ఛత్ ప్రీత్యా మహీపతిః తస్యాభిషేక సంభారాన్ దృష్ట్వా భార్యాథ కైకేయీ. Very good. Bahu samyak. Prabhat Singh. राम राम. हाँ. पूर्वं दत्तवरा देवी वरमेन मया च विभाषणं च रामस्य भरतस्याभिषेचनम् स सत्यवचनाद्रजा सत्यवचनाद्राजा सत्यवचनाद्रजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियम् स जगाम वनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचन निर्देशात् कैकेय्याः प्रियकारणात्. Very good. The akara, you can make it a bit more full. Priya karanat. Ujjwala. Nani? राम राम भगिनी. तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरन्दयतो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः. नारीणामुत्तमा वधूः. नारीणामुत्तमा वधूः. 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 Very good. Chandrakala. राम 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 भगिनी. राम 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 भगिनी. Please read. सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च शृङ्गवेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा विषादाधिपतिं प्रियं गुहेन सहितो रामः लक्ष्मणेन च सीतया तेवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः. Very good. Thank you. Shri Devi and Shri Vardhini.
चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसखं कृत्वा रममाणः मणित्रयः देवगन्धर्वसङ्काशाः तत्र ते न्यवसन् सुखम् चित्रकूटं दधिरामे पुत्रशोकातुरस्तथा राजा दशरथ स्वर्गं जगाम विलपन् सुतं मृते तु तस्मिन् भरतः वसिष्ठ प्रमुखैर्द्विजैः. Very good. Very nice. Yeah. Priya. Good. Hello. Yes, please. नियुज्यमानो राज्याय नैचद् राज्यं महाबलः स जघाम वनं वीरः रामपादप्रसादः रामपादप्रसादकः रामपादप्रसादकः गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातं रामं भ्रातरं रामम् अयाचत् भ्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव धर्मज्ञ इति रामं वचो ब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशः सुमुखः सुमहायशाः सुमहायशाः. Very good. Thank you. Yeah. Then Ramesh. Ram. May I audible? Yes. 36. Yes. न चैच्छत् पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततः भरतं भरताग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धोजितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रः दण्डकान् प्रविवेशः. Thank you. Samyak. Very good. Thank you. We will continue with the 41st shloka. Radhashri. Ram. Can you turn on your video? Nice. Yeah. Pravishyatu maharanyam. प्रविश्यतु महारण्यम् Ramo Rajivalochanaha. रामो राजीवलोचनः
रामो राजीवलोचनः विराधं राक्षसं हत्वा विराधं राक्षसं हत्वा विराधं राक्षसं हत्वा शरभङ्गं ददर्शः शरभङ्गं ददर्शः शरभङ्गं ददर्शः प्रविश्यतु महारण्यं रामो राजीवलोचनः प्रविश्यतु महारण्यं रामो राजीवलोचनः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं Radhashi? Ram. You couldn't hear? सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव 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 जग्राहैन्द्रं शरासनम् जग्राहैन्द्रं शरासनम् जग्राहैन्द्रं शरासनम् सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव अगस्त्यवचनाच्चैव sorry, wait. अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् अगस्त्यवचनाच्चैव जग्राहैन्द्रं We will do the half shloka again. Sutikshnan chapyagasthyan cha
अगस्त्य भ्रातरं तथा सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तथा सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् खड्गं च परमप्रीतः खड्गं च परमप्रीतः खड्गं च परमप्रीतः तूणी चाक्षयसायकौ तूणी चाक्षयसायकौ तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वसतस्तस्य रामस्य वसतस्तस्य रामस्य वने वनचरैः सह वने वनचरैः सह वने वनचरैः सह खड्गं च परमप्रीतः तूणी चाक्षयसायकौ खड्गं च परमप्रीतः तूणी चाक्षयसायकौ खड्गं च परमप्रीतः तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह वसतस्तस्य रामस्य वने वनचरैः सह वसतस्तस्य रामस्य वने वनचरैः सह खड्गं च परमप्रीतः तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह खड्गं च परमप्रीतः तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह खड्गं च परमप्रीतः तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे ऋषयोऽभ्यागमन् सर्वे ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् वधायासुररक्षसाम् वधायासुररक्षसाम्
सतेषां प्रतिशुश्राव सतेषां प्रतिशुश्राव सतेषां प्रतिशुश्राव राक्षसानां तथा वने राक्षसानां तथा वने राक्षसानां तथा वने ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् ऋषयोऽभ्यागमं सर्वे वधायासुररक्षसाम् ऋषयोऽभ्यागमं सर्वे वधायासुररक्षसाम् सतेषां प्रतिशुश्राव राक्षसानां तथा वने तेषां प्रतिशुश्राव राक्षसानां तथा वने सतेषां प्रतिशुश्राव राक्षसानां तथा वने ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् सतेषां प्रतिशुश्राव राक्षसानां तथा वने ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् सतेषां प्रतिशुश्राव राक्षसानां तथा वने ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् सतेषां प्रतिशुश्राव राक्षसानां तथा वने प्रतिज्ञातश्च रामेण प्रतिज्ञातश्च रामेण प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् वधः संयति रक्षसाम् वधः संयति रक्षसाम् ऋषीणामग्निकल्पानाम् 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 दण्डकारण्यवासिनाम् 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 प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् ऋषीणामग्निकल्पानाम् दण्डकारण्यवासिनाम् ऋषीणाम् अग्निकल्पानाम् दण्डकारण्यवासिनाम् ऋषीणाम् अग्निकल्पानाम् दण्डकारण्यवासिनाम् प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् ऋषीणामग्निकल्पानाम् दण्डकारण्यवासिनाम् प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् ऋषीणामग्निकल्पानाम् दण्डकारण्यवासिनाम् प्रतिज्ञातश्च रामेण
वधः संयति रक्षसां ऋषीणाम् अग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता तेन तत्रैव वसता तेन तत्रैव वसता जनस्थाननिवासिनी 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 विरूपिता शूर्पणखा विरूपिता शूर्पणखा विरूपिता शूर्पणखा राक्षसी कामरूपिणी राक्षसी कामरूपिणी राक्षसी कामरूपिणी तेन तत्रैव वसता जनस्थाननिवासिनी तेन तत्रैव वसता जनस्थाननिवासिनी तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी निरूपिता शूर्पणखा राक्षसी कामरूपिणी निरूपिता शूर्पणखा राक्षसी कामरूपिणी तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी तेन तत्रैव वसता जनस्थाननिवासिनी निरूपिता शूर्पणखा राक्षसी कामरूपिणी Once more. तेन तत्रैव वसता जनस्थाननिवासिनी निरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् ततः शूर्पणखा वाक्यात् ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् उद्युक्तान् सर्वराक्षसान् उद्युक्तान् सर्वराक्षसान् खरन्त्रिशिरसञ्चैव खरं त्रिशिरसञ्चैव खरं त्रिशिरसञ्चैव दूषणं चैव राक्षसम् दूषणं चैव राक्षसम् दूषणं चैव राक्षसम् ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् खरन्त्रिशिरसञ्चैव दूषणं चैव राक्षसम् हरं त्रिशिरसञ्चैव दूषणं चैव राक्षसम् हरं त्रिशिरसञ्चैव
दूषणं चैव राक्षसम् ततः शूर्पणखावाक्यात् उद्युक्तान् सर्वराक्षसान् खरन्त्रिशिरसञ्चैव दूषणं चैव राक्षसम् ततः शूर्पणखावाक्यात् उद्युक्तान् सर्वराक्षसान् हरन्त्रिशिरसं चैव दूषणं चैव राक्षसम् ततः शूर्पणखावाक्यात् उद्युक्तान् सर्वराक्षसान् हरन्त्रिशिरसं चैव दूषणं चैव राक्षसम् निजघानरणे रामः निजघानरणे रामः निजघानरणे रामः तेषां चैव पदानुगान् तेषां चैव पदानुगान् तेषां चैव पदानुगान् वने तस्मिन् निवसता वने तस्मिन् निवसता वने तस्मिन् निवसता जनस्थाननिवासिनाम् जनस्थाननिवासिनां निजघानरणे रामः Excuse me. निजघानरणे Wait. निजघानरणे रामः तेषां चैव पदानुगान् निजघानरणे रामः तेषां चैव पदानुगान् निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनाम् वने तस्मिन् निवसता जनस्थाननिवासिनां वने तस्मिन् निवसता जनस्थाननिवासिनां निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनाम् वने तस्मिन् निजघान निवसता पूर्णश्लोक निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसान्निहतान्यासन् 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 सहस्राणि चतुर्दश सहस्राणि चतुर्दश सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा ततो ज्ञातिवधं श्रुत्वा ततो ज्ञातिवधं श्रुत्वा रावणः
क्रोधमूर्छितः रावणः क्रोधमूर्छितः रावणः क्रोधमूर्छितः रक्षसान्निहतान्यासन् सहस्राणि चतुर्दश रक्षसान्निहतान्यासन् सहस्राणि चतुर्दश रक्षसान्निहतान् सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः रक्षसान्निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः रक्षसान्निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः रक्षसान्निहतान् सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास सहायं वरयामास सहायं वरयामास मारीचन्नाम राक्षसम् मारीचन्नाम राक्षसम् मारीचन्नाम राक्षसम् वार्यमाणः सुबहुशः वार्यमाणः सुबहुशः वार्यमाणः सुबहुशः मारीचेन स रावणः मारीचेन च रावणः मारीचेन स रावणः सहायं वरयामास मारीचन्नाम राक्षसम् सहायं वरयामास मारीचन्नाम राक्षसम् सहायं वरयामास मारीचन्नाम राक्षसम् वार्यमाणः सुबहुशः मारीचेन स रावणः वार्यमाणः सुबहुशः मारीचेन स रावणः वार्यमाणः सुबहुशः मारीचेन स रावणः सहायं वरयामास मारीचन्नाम राक्षसम् वार्यमाणः सुबहुशः मारीचेन स रावणः सहायं वरयामास मारीचन्नाम राक्षसम् वार्यमाणः सुबहुशः मारीचेन स रावणः सहायं वरयामास मारीचन्नाम राक्षसम् वार्यमाणः सुबहुशः मारीचेन स रावणः
Dhanyavadaha. We will practice, but before that, there are a few questions. I'll try to answer some of them, and then we will try to practice. So there's one question on my name. I am sorry, I forgot to tell today. So our teacher, Srimati Soumya Nagraj, is unable to take for a couple of days. So my name is also Soumya. Okay, my name is Soumya Krishnapur. So I'm just filling in for her. She will be back the day after tomorrow. Okay. Are the 100 shlokas in Sankshepa Ramayanam told by sage Narada to Valmiki Muni? Not all 100. See, the first few questions where Naradam Paripapracha Valmikir Muni Pungavam. So from Konvasmin Sampratan Loke, right? So there is a set of questions that Valmiki asks, right? So then from the 6th or the 7th shloka, Narada starts to reply. So initially he describes the glory of Rama, the various qualities of Rama, and then he describes the entire story of the Ramayana in brief. That is how it goes. So a very important thing for those who are interested. So what we have is, there is a course which is coming up on the meaning of Sankshepa Ramayanam. Right. So it is a new course which has been announced just today. Everybody should have received it in your emails, hopefully. So there is a new course on the meaning of Sankshepa Ramayanam, which will be taught by our the founder of Vyoma, Shri Dr. Venkata Subramanian P. Okay. So this is the course page. I will share the link. It should also, since you are all registered for our portal, you should have received it. Otherwise, it will also be visible on the front page very soon. So this is a course in which Dr. Venkat Subramanian P, he will be teaching the meaning of Sankshepa Ramayanam, all the 100 verses. Okay, so it is together. First we learn chanting, and then from 20th of March, okay, he will be teaching the meaning. So we will learn the meaning, and on Ramanavami, which is the 30th of March, we will do a Samarpanam of the Sankshepa Ramayanam to Bhagavan Sri Rama. That is the Sankalpa that has been given by the Gurus. So request all of you to please enroll for this course, in which you will understand, you'll get the answers to a lot of questions which are asked today. The background of the Sankshepa Ramayana, what exactly happens, what is Narada telling to Rama, and so on. Okay. So that was one thing which I wanted to answer. Then okay, there are a couple of Ucharana questions which I want to take. So Ramam Dasharatha Priyam or Kaikeya Priyakaranat. So there's a question, is it Dasharatha Priyam or Dasharatha Priyam? Both of them are wrong. It is neither double pakara nor the f sound. The f or the f sound, that is where we touch the lower lip with the upper teeth. That sound is not there in Samskrita. In cases like this, right? Let me just quickly take that shloka. Okay. Yeah. Kaikeya Priyakaranat. Right? It is not double prakara, right? And it is also not f, it is a uff, right? Upadhamaniya is a technical name we call for that sound. Whenever the visarga, this double dot is called the visarga, whenever it is followed by pa or pha, right? Dasharatha Priyam. There is a special sound called Upadhamaniya, which is like blowing. The word Upadhamaniya comes from
Like when you blow to say there is fire and you want to make it burn bright, you blow, right? So like that, we round the mouth and the air is expelled forcefully. That sound is called Upadhmaniya. It is a special sound. By listening to the audio again and again, you will be able to learn, right? Kaikeya priyakaranat, that so the visarga, the air is being expelled out, and it is by bringing both the lips together, you have to cut the flow of air. That is the sound of Upadhmaniya. Antah pura, right? Rama pathati. Those are all examples of Upadhmaniya. Again, there is one more question on what we call technically as a Parasavarna. Say, for example, Rishinam, Agnikalpanam. Okay, here it is not there. Okay, say, for example, here, Kharan Trishirasam Chaiva or Kharam Trishirasam Chaiva. So in this context, actually both are technically correct, using an Anuswara and using the fifth letter of the following Varga. Since it is Ta, it becomes Kharan Trishirasam. Again, when there is Cha, it becomes the fifth letter of Chavarga, which is Nya. So Trishirasam Chaiva. Kharan Trishirasam Chaiva. Parasavarna is optional, but it is considered as a very good part of chanting well. Okay, so it is good if you implement it, but whichever you choose, whether doing Parasavarna or not, it has to be uniform throughout the chanting. That is very important, right? So you cannot say do Parasavarna in one case and not do in one case. That wouldn't be good. Follow consistently. We are teaching with Parasavarna, so it is better if you practice with the Parasavarna. Now there is a question on that. When there is at the end of the pada, like Rishinam Agnikalpanam Dandakaranya Vasinam, what should we do there? See, in this chanting, what we are doing is we are taking a pause at the end of each pada. Pratignyataschramena vadhassanyati rakshasam Rishinam Agnikalpanam Dandakaranya Vasinam. So when you are pausing at the end of the pada, there will be no Parasavarna, there will be Ma. So Agnikalpanam, then Dandakaranya Vasinam. So after you practice well, if you are chanting the whole line together, okay, then you can do Parasavarna there also. Rishinam Agnikalpanam Dandakaranya Vasinam. In that case, there should be no break in between. But for now, for this course, since it is a beginner course, we are learning to chant, we are giving a pause at the end of each pada. Will you be sharing an audio video of the entire shloka recital by the Guru for practice? Yes, Soumya Bhagini will do that. So there will be a couple of practice classes at the end in which the entire this will be recited. There is also an audio product available by Vyoma Labs, which has been chanted by scholars. You can also refer to it for practice. This one will also be shared once she teaches the entire Sankshepa Ramayana. Where to get the Sankshepa Ramayana book? You can get it through our Vyoma Labs. Like the course itself has the link to buy the book, right? So in this new course, also the link is given here. So to buy the physical book, if you click on here, so Digital Sanskrit Guru is our website in which the book is available. The hard copy, those who are in India can get that. Otherwise, there is an online flip book which is also available, which you will be able to buy from the links given here. The same links are also given in this Learn to Chant course. Do we have to register again for the translation course? Yes, please, because that's a different course. You just go to this page and click on the enroll for free button.
you will be able to join that course. Okay. So if there is any problem, if you are if you have ordered and did not get the book, please contact our support number. So there is a number given here, 94808-65623, and we have the support email. Please call them or write an email. They will definitely respond to you. Okay. So what is a flip book? It is just an online book. It is like you can access it through the portal. It will be like turning the pages. You won't be able to download it, but you will be able to see the entire book online. Okay. I think that's it about the actual questions. There are some questions about the story of Ramayana or some meanings of it, which, as I said, please join this course. He is my guru also and much more qualified. He has spent almost his life with the Ramayana, Parayana and Upanyasa. He has done Parayana of the entire Ramayana hundreds of times. Okay, so please join the course and listen to it to benefit by a lot of insights along with the direct meaning. You will also get a lot of insights from commentaries. Okay. I think we'll stop here. We have reached 8 o'clock. So what we will do is tomorrow we will start by practicing these 10 shlokas. We didn't get to practice the shlokas today. I will recite these 10 shlokas first, and then we will practice these 10, and then we will learn the next 10 shlokas. At the end, we will see if there is time, we will recap the earlier shlokas. Okay. So we will stop here with Loka Prarthana. Swasti prajabhyah paripalayantam nyayena margena mahim mahishaah go brahmanebhyah shubhamastu nityam loka samasta sukhino bhavantu loka samasta sukhino bhavantu loka samasta sukhino bhavantu. Ram Ram Ram.